समृद्धे भारतीय वाङ्मये आयुर्वेदः अद्वितीय ज्ञानार्णवः अस्ति। अस्य ग्रन्थस्य वैशिष्ट्यम् उपयोगिता च भारतीय मनीषिभिः विविधसंहितानां गहनाध्ययनैः परिभाषिता। तदनु आयुर्वेदस्य सिद्धान्तेषु हितायु सुखायु स्वास्थ्य चिकित्सा ऋतुचर्या दिनचर्या स्वस्थवृत्त रसायनादि विषयाणां महत्त्वं सविस्तरं प्रतिपादितम्। ऋतूनाम् अनुसारं वायु जल तापमान मृत्तिका वृक्ष वनस्पत्यादिषु च परिवर्तनं भवति। अतः अस्माभिः तदनुसारं जीवनशैल्याहारयोः परिवर्तनं कर्तव्यमिति आयुर्वेदे षड् ऋतवः इत्थं वर्णिताः। मासेर्द्विसङ्ख्यैर्माघाद्यैः क्रमात् षड् ऋतवः स्मृताः। शिशिरोऽथ वसन्तश्च ग्रीष्मो वर्षा शरद्धिमाः। तत्र माघ फाल्गुन मासयोः शिशिर ऋतुः, चैत्र वैशाख मासयोः वसंत ऋतुः, ज्येष्ठाषाढ़ मासयोः ग्रीष्म ऋतुः, श्रावण भाद्रपद मासयोः वर्ष ऋतुः, आश्विन कार्तिक मासयोः शरद ऋतुः, मार्गशीर्ष पोष मासयोः हेमंत ऋतुः च भवन्ति। तद्यथा वर्षा शीतो चित्तांगानां सहसैवार्क रश्मिभिः तप्तानां संचितं वृष्टौ पित्तं शरदि कुप्यति। अर्थात सूर्यस्य प्रखर किरणैः औष्ण्यं प्राप्य यदा वर्षर्तौ शरीरे सात्म्यं जायते तदा शरीरे संचितं पित्तं शरदृतौ कुपितं भवति। एतदर्थं तिक्त मधुर कषाय रसयुक्तं शाल्युष अम्ल मधुर रसयुक्तं लघ्वाहारं च सेवनीयम्। ऋतौ जातानां फलानाम् आहारः तस्मिन्नेव ऋतौ श्रेयस्करः भवति। आधुनिक वैज्ञानिकाध्ययनेन ज्ञायते यत् नित्यं पर्याप्तमात्रायां फलानां सेवनं स्वास्थ्याय लाभप्रदं भवति। तावत् अष्टाङ्गहृदयानुसारं शरद ऋतोः परिहर्तव्यांशानां ज्ञानमपि अत्यावश्यकम्। रात्रौ यवक्षारस्य अतिभोजनस्य दधि तैलवसायुतानां पदार्थानां सेवनं नैव कर्तव्यम्। तदनु शरद ऋतौ अतितीक्ष्णोष्णद्रव्याणां सेवनं दिवाशयनम् आतपे चिरकालं यावत् उपवेशनादिकं वा अहितकरं भवति। शरद ऋतौ उपवासाचरणं स्वास्थ्यप्रदं भवति। अत एव भारतीय संस्कृतौ शरद ऋतोः आरम्भे शारदीय नवरात्रावसरे नवदिवसात्मकः उपवासः अस्ति समुपवर्णितः। शरद ऋतुकाले विशेष व्यवहार कारणात् शरीरवेदना संक्रमणं रोग प्रतिरोधक शक्ति क्षयादयः समस्याः भवितुमर्हन्ति। अतः समुचिताहार विहारस्य स्वस्थवृत्तस्य सद्व्रतस्य दिनचर्यायाः रात्रिचर्यायाः च समुचितपालनम् आवश्यकं भवति। आयुर्वेद सम्बद्धेषु ग्रन्थेषु न केवलं चिकित्सकीय विषयाणां वर्णनं प्राप्यते प्रत्युत जीवनपर्यन्तम् आचरणव्यवहार दैनन्दिन जीवनादीनामपि आचारसंहिता अत्र समुपदिष्टा। वार्तावलीवृत्तं डीडी न्यूज़।